सुप्रभातं सर्वेभ्यः सर्वाभ्यश्च नमो नमः। श्रीरामभुजङ्गप्रयातस्तोत्रम् एकादशः श्लोकः। त्वमेवासि दैवं परं मे यदेकं सुचैतन्यमेतत् त्वदन्यं न मन्ये यतो भूदमेयं वियद्वायुतेजो जलोर्व्याधिकार्यं चरं चाचरं च जलोर्व्याधिकार्यं चरं चाचरं च। भो विभो, जगतः एकमेव द्वितीयः परमात्मः भवानेव वर्तते। आकाशः, वायुः, अग्निः, जलं, पृथिव्यादि पञ्चभूतेभ्यः चराचरवस्तुभ्योऽपि चैतन्यप्रदम् ऊहातीतं परदैवं भवन्तं त्यक्त्वा अन्यान् देवान् अहं न भावये इति।